ಧ್ವನಿ ಮೀಡಿಯಾ, ನಿಮ್ಮ ಧ್ವನಿಗೆ ನಮ್ಮ ಧ್ವನಿ.
ಧ್ವನಿ ಮೀಡಿಯಾ, ನಿಮ್ಮ ಧ್ವನಿಗೆ ನಮ್ಮ ಧ್ವನಿ. ಸಮಸ್ತ ಅನಂತರಮಾಂಗಲ್ಯಾರುತ್ಯರ್ಥಂ ವೈರಿಪ್ರಯುಕ್ತಗತ್ಯಾರ್ಥಂ ಬಾಧಾನಾಂ महागणाधीश्वर ब्रह्मण्येश्वर पूर्वगा श्री ब्रह्मशास्त्रा यत्प्रधानः बिंब प्रतिष्ठापनाख्यम मदंगत्वेन महायोगपूर्वगा वास्तुपूजा पुरस्सरा प्रतिष्ठांगभव अधिवासोपसैता पंचविंशति कलशाकादनाख्यम आचार्यकुम्भकेन कारयिष्ये.
Iti
Om
भास्करं यस्मात् पुष्कराणेन तैलान्तिं प्रेरिलमे देवतापृष्ठामहतं मूर्तता सिद्धं प्रतिष्ठाकमनादिग्निमास्य प्रतिष्ठाकारे आदिकार्यं मूर्तदेवता मंगलदेवता श्रीकृष्णं नास्तिकं सर्वतां पूर्वं नारिकेलफलम् आचार्यायं प्रदयते मम ओं सर्वे